अथ श्री सूतसंहिता शिवमहात्म्यखंडे ऊचुः नैमीषी ऊचु नीलकंठस्य शूलिनः ब्रोहि पूजा विधिं विद्वन् कृपया भुक्तिमुक्तिदम् सूतौ उवाच वक्ष्ये पूजाभिधिम् विप्राह शृणुध्वम् भुक्तिमुक्तिदम् श्रुतिस्मृत्युदितम् कर्म कृत्वा श्रद्धा पुरःसरम् स्नात्वा शुद्धे समे देशे गोमयेनोपलेपिते समासीनः सदा मौनी निश्चलोदङ्मुखः सुखी विचित्रमासनम् तत्र निधाय ब्रह्मवित्तमाः आगस्त्येनैव शास्त्रेण प्रोक्तलक्षणलक्षितम् आदाय श्रद्धया विप्राह शिवलिङ्गम् समाहितः तत्रैवाह्यदेवेशम् प्रणवेन हृदि स्थितम् अर्घ्यम् दत्त्वा मुनिः पूर्वोक्तेनैव मन्त्रतः पाद्यमाचमनम् चैव पुनः पूर्वोक्तमन्त्रतः पुनः स्नाप्य महादेव मापोहिष्ठादिभिः तथा पुरुषसूक्तेन श्रीमत्पञ्चाक्षरेण च पुनराचमनम् दत्त्वा प्रतिष्ठाप्यासने हरम् दत्त्वा वस्त्रम् मुनिश्रेष्ठाः प्रणवेन समाहितः उपवीतम् पुनर्दत्त्वा भूषणानि च सादरम् गन्धम् पुष्पम् तथा धूपम् दीपम् चैवादरेण च श्रीमत्पञ्चाक्षरेणैव प्रणवेन युतेन च हविर्निवेद्यदेवाय पानीयेन सहादरात् पुनराचमनं दत्त्वा ताम्बूलं सोपदंशकम् दत्वा दत्त्वानुलेपञ्च प्रणम्य भुवि दण्डवत् लौकिकैर्वैदिकैः स्तोत्रैः स्तुत्या हृदि विसर्जयेत् प्रणवेन महादेवम् सर्वज्ञं सर्वकारणम् ब्रह्मचारी गृहस्थश्च बाणप्रस्थश्च सुव्रताः एवम् दिने दिने देयम् पूजये दम्बिकापतिम् सन्यासी देवदेवेशम् प्रणवेनैव पूजयेत् नमोऽन्तेन शिवेनैव स्त्रीणाम् पूजा विधीयते विरक्तानाम् च शूद्राणामेवम् पूजा प्रकीर्तिता अन्येषामपि सर्वेषाम् नराणां मुनिपुङ्गवाः पूजा देवालयं दृष्ट्वा प्रणामस्तस्य कीर्तितः एवम् पूजा कृता येन सफलम् तस्य जीवितम् पूजया भुक्तिमाप्नोति पूजया मुक्तिमापनुयात पुरा कस्चिन महापापी पुल कसह पुरुषा धमा ब्राह्मणानाम कुलम हत्वा गवाम बेदविदां बराह आपहरित्य धनमार्गे प्राणी हिंसा पुरस्सरम स्वच्छन्दम् निर्घृणो विप्राश्च चारत्पृथिवीतले तस्य मित्रमभूत् कश्चित् ब्राह्मणो गणिकापतिः तस्मै दत्तम् धनम् किञ्चित् पुल्कसेन द्विजोत्तमाः स पुनर्ब्राह्मणस्तुष्टो मतिम् तस्मै प्रदत्तवान् ब्राह्मण उवाच सुबन्धो मम दुर्बुद्धे त्वया पापानि निर्घृणा कृतानि सर्वदा मूढ त्वहो किं ते फलिष्यति इत्येवम् बहुधा विप्रह उल्कसं प्रत्यभाषत सोपि बिप्रवचह श्रुत्वा बहुशः पंडितोत्तमः काले महतादांतः पुलकसः पुरुषाधमः जन्मान्तर सहश्रेषु कृतपुण्यबशेन च प्रणम्यदण्डवद्विप्रम् पप्रच्छ ब्रह्मवित्तमाः पुल्कसौवाच देवविप्रसुबन्धो मे मया सर्वत्र सर्वदा महाघोराणि पापानि कृतानि मम नायक किम् करोम्यहमद्यास्मिल्लोके मूढोऽतिनिर्घृणः तद्बदातिभयाविष्टम् मानसम् मम सन्ततम् ब्राह्मण उवाच साधु साधु त्वयाद्योक्तम् तव वक्ष्य हितम् शृणु पुण्यक्षेत्रे महातीर्थे पुराणे वसुधातले मुनिभिः सिद्धगन्धर्वैरमरैश्च सुसेविते श्रीमद्व्याघ्रपुरे यत्र प्रनृत्यत्यम्बिकापतिः तत्र भक्तिपरो भूत्वा स्नात्वा प्रातः समाहितः दृष्ट्वा दभ्रसभां दूरे प्रणम्या भुवि दण्डवत् योगिनां भोगिनां नीणाम् दत्त्वा सर्वस्वमर्जितम् स्थानस्यास्य भये जाते रक्षणं कुरु यत्नतः सूत उवाच एवम् द्विजोक्तमेनोक्तः पुल्कसः पुरुषाधमः श्रीमद्व्याघ्रपुरं पुण्यं गतः श्रद्धा पुरःसरम् ब्राह्मणोऽपि सहानेन श्रद्धया मुनिपुङ्गवाः प्राप्तवानेतदत्यन्तम् श्रद्धया स्थानमुत्तमम् पुल्कसः श्रद्धया स्नात्वा ब्राह्मणा वेदवित्तमाः योगिभ्यश्च तथान्येभ्यो दत्त्वा सर्वस्वमर्जितम् श्रीमद्दभ्रसभाम् नित्यम् ब्राह्मणा वेदपारगाः दूरे दृष्ट्वा नमस्कृत्वा बहिर्द्विजाः उवास सुचिरम् कालमेवम् कृत्वा दिने दिने चिरगते काले पुल्कसः पुण्यगौरवात् तत्रैव मरणं गतः स पुनर्मरणादूर्ध्वम् भुक्त्वा भोगाननेकषः श्रीमद्व्याघ्रपुरेशस्य प्रसादादम्बिकापतेः अवाप परमाम् मुक्तिमभिघ्नेन द्विजोत्तमाः ब्राह्मणोऽपि तथैवास्मिन् स्थाने प्रातः समाहितः स्नानं कृत्वा महादेवमम्बिकापतिमीश्वरम् पूजयामास पूर्वोक्तप्रकारेण महेश्वरम् तस्यापि ब्रह्मविच्छ्रेष्ठाः पूजया परमेश्वरः श्रीमद्दभ्रसभानाथः प्रददौ मुक्तिमीश्वरः बहवो वेदविश्रेष्ठाः पूर्वोक्तेनैव वर्त्मना शिवलिङ्गार्चनम् कृत्वा विमुक्ता भवबन्धनात् केचिद्वाराणसीम् गत्वा पूज्य पूर्वोक्तवर्त्मना महादेवम् महात्मानम् विमुक्ता भवबन्धनात् के श्रीसोमनाथाख्यं के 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 केचित् केदारमद्भुतम् केचिच्छ्रीपर्वतम् मुख्यम् केचिद् गोपर्वतम् नराः केचिद्दक्षिणकैलासम् केचिदग्नीश्वराभिदम् केचिच्छीहरतीर्थाख्यम् केचिद् वृद्धाचलाभिधम् केचिद्वल्मीकमाश्चर्यम् केचिद् व्यालास्य सङ्गितम् केचिद् रामेश्वरं पुण्यम् केचित् कान्तारमादरात् प्राप्य पूर्वोक्तमार्गेण शिवम् पूज्य द्विजोत्तमाः अनायासेन संसाराद् विमुक्ता वेदवित्तमाः केचित् स्वे स्वे गृहे देवम् समाराध्य यथा बलम् पूर्वोक्तेनैव मार्गेण विमुक्ता भवबन्धनात् केचिद्भोगेच्छया देवम् पूर्वोक्तेनैव वर्त्मना श्रद्धया पूज्य देवेशम् भुक्तवन्तो महासुखम् किमत्र बहुनोक्तेन श्रूयताम् मुनिपुङ्गवाः पूजया सर्वजन्तूनाम् भोगमोक्षौ च नान्यथा तस्माद्भवन्तोऽप्यमुना पूर्वोक्तेनैव वर्त्मना पूजयध्वम् महादेवम् मुक्तिफलप्रदम् इति श्रुत्वा मुनिश्रेष्ठाः सूतम् सर्वार्थसागरम् प्रणम्य पूजयामासुः शङ्करम् शशिभूषणम् तेषाम् पुत्राश्च पौत्राश्च ज्ञातयः सुहृदो जनाः पूजया मासुरीशानम् मुनिभिस्तैः प्रचोदिताः पूजया सदृशम् पुण्यम् नास्ति लोकत्रयेष्वपि पूजयैव महादेवः शङ्करः परमेश्वरः बिरूपाक्षः शिवो नित्यम् प्रसीदति पूजिते देवदेवेशे पुराणे सर्वकारणे पूजिता देवताः सर्वा इति वेदान्तनिश्चयः भोगं मोक्षम् च लभते नात्र कार्या विचारणा इति श्रीस्कन्दपुराणे श्रीसूतसंहितायाम् शिवमाहात्म्यखण्डे ईश्वरपूजाभिधानम् नाम चतुर्थोऽध्यायः अथ पञ्चमोऽध्यायः नैमिषीया ऊचुः भगवन् सर्वशास्त्रार्थपरिज्ञानवताम्बर ब्रूहि पूजाविधिम् शक्तेः परायाः सङ्ग्रहेण तु सूत वक्ष्ये पूजाविधिम् शक्तेः पराया आस्तिकोत्तमाः अत्यन्तश्रद्धया सार्धम् शृणुध्वम् भुक्तिमुक्तिदम् पूजा परायास्तु द्विविधा परिकीर्तिता बाह्याभ्यन्तरभेदेन बाह्या तु द्विविधा मता वैदिकी तान्त्रिकी चेति द्विजेन्द्रास्तान्त्रिकी तु सा तान्त्रिकस्यैव नान्यस्य वैदिकी वैदिकस्य हि इत्थम् समस्तदेवानाम् पूजाभिप्रा व्यवस्थिता अविद्यायान्यथा पूजाम् कुर्वन् पतति मानवः आसनावाहने चार्घ्यम् पाद्यमाचमनम् तथा स्नानम् वासोत्तरीयम् च भूषणानि च सर्वशः गन्धपुष्पम् तथा धूपम् दीपमन्नेन तर्पणम् माल्यानुलेपनम् चैव नमस्कारम् विसर्जनम् सर्वम् मातृकया कुर्यान्मातृका मन्त्रनायिका मातृकाव्यतिरेकेण मन्त्रा नैव हि सत्तमाः मातृका च त्रिधा स्थूला सूक्ष्मा सूक्ष्मतरापि च गुरूपदेशतो ज्ञेयो नान्यथा शास्त्रकोटिभिः अथाभ्यन्तरपूजायामधिकारो भवेद्यदि त्यक्त्वा बाह्यामि माम् पूजामाश्रये बुधः पूजायाभ्यन्तरा सापि द्विविधा परिकीर्तिता साधारा च निराधारा निराधारा महत्तरा साधारा या तु साधारे निराधारा तु संविदि आधारे वर्णसंक्लिप्तविग्रहे परमेश्वरी आराधयेदतिप्रीत्या गुरुणोक्तेन वर्त्मना या पूजा संविदि प्रोक्ता सा तु तस्याम् मनोलयः संविदेव पराशक्तिर्नेतरा परमार्थतः अतः संविदि ताम् नित्यम् पूजयेन्मुनिसत्तमाः संविदरूपातिरेकेण यत्किञ्चित् प्रतिभासते स हि संसार आख्यातः सर्वेषामात्मनामपि अतः संसारनाशाय साक्षिणीमात्मरूपिणीम् आराधयेत् पराम् शक्तिम् प्रपञ्चोल्लासवर्जिता संविद्वाचकशब्देन संविद्रूपामनाकुलः अर्चयेदादरेणैव शिवामादौ महामतिः पुनः समस्तमुत्सृज्य स्वपूर्णाम् परसंविदम् स्वात्मनैवानुसन्धाय पुनस्तच्चाविसर्जयेत् स्वानुभूत्या स्वयम् साक्षात् स्वात्मभूताम् महेश्वरीम् पूजयेदादरेणैव पूजा सा पुरुषार्थदा पूजाभिधिर्मया शक्तेः प्रोक्तो वेदैकदर्शितः पूजयध्वम् भवन्तोऽपि मुदा मुक्तवर्त्मना इति श्रीस्कन्दपुराणे श्रीसूतसंहितायाम् शिवमाहात्म्यखण्डे शक्तिपूजाविधिर्नाम पञ्चमोऽध्यायः अथ षष्ठोऽध्यायः नैमिषीया ऊचुः भगवन् शिवभक्तस्य कथम् पूजा प्रकीर्तिता फलम् च कीदृशम् प्रोक्तम् पूजायास्तद्वदादरात् सूतौ वाच वक्ष्ये पूजाविधिम् विप्राः शिवभक्तस्य सादरम् शृणुध्वम् श्रद्धयोपेताः कुरुध्वम् यत्नतः सदा येन केन प्रकारेण शिवभक्तस्य जायते मनस्तृप्तिस्तथा कुर्यात् पूजा सैव मयोदिता शुद्धतोऽयम् समादाय शिवभक्तस्य सादरम् पादं प्रक्षालयेत्सापि पूजा विप्रागरीयसी तैलाभ्यङ्गं तथा पूजाम् प्रवदन्ति मनीषिणः गात्रमर्दनमप्यस्य शिवभक्तस्य सुब्रताः अन्नपानप्रदानम् च प्रोक्ता पूजा गरीयसी अर्थदानम् च पूजा स्याद् वस्त्रदानमपि द्विजाः च वनितादानमेव च च गोदानम् तिलदानमपि द्विजाः जलपात्रप्रदानम् च गृहदानं तथैव च तालवृन्तप्रदानं च पात्रदानं तथैव च छत्रपादुकयोर्दानम् शय्यादानं तथैव च शिवभक्तस्य पूजेति प्रवदन्ति विपश्चितः पुरा कश्चिद् वैश्यः समृद्धो भून्महीतले तस्य पुत्राः समुत्पन्नाश्चत्वारो वेदवित्तमाः तेषाम् ज्येष्ठतमः पुत्रः सत्यवादी महाधनः सर्वभूतानुकम्पी च परायणः शिवभक्तः सदा विप्राः प्रसन्नो नियताशनः जन्ममृत्युभयाक्रान्तस्त्वरमाणो विमुक्तये श्रीमद्बाराणसीमेत्य ब्रह्मविष्णुवादिसेविताम् स्वधनम् शिवभक्तेभ्यः प्रदत्त्वा श्रद्धया सह पूजया शिवभक्तानां विमुक्तः कर्मबन्धनात् द्वितीयो वैश्यपुत्रस्तु धनिकोऽतीव सुब्रताः सोमनाथं महास्थानं सर्वकामफलप्रदम् समागत्य सह स्वस्य भार्यया वेदवित्तमाः सर्वस्वं शिवभक्तेभ्यः प्रदत्त्वा श्रद्धया सह पूजया शिवभक्तानां तथा मुक्तिमवाप्तवान् पुत्रस्तृतीयो वैश्यस्य प्रोज्झिताशेषबान्धवः अन्यायेनैव मार्गेण वर्तमानश्चिरम् द्विजाः महाधनपतिर्भूत्वा पूर्वपुण्यबलेन सह श्रीमद्व्याघ्रपुरम् पुण्यम् समागत्य द्विजोत्तमाः अन्नपानम् तथा वस्त्रम् चन्दनम् पुष्पमेव च ताम्बूलम् शिवभक्तेभ्यः प्रदत्त्वा श्रद्धया सह संवत्सरत्रयम् कृत्वा पूजामेव द्विजोत्तमाः पूजया शिवभक्तानाम् विमुक्तः कर्मबन्धनात् वैश्यपुत्रश्चतुर्थोऽपि ब्राह्मणानविचारतः हत्वा सर्वधनम् तेषाम् समादाय मुनीश्वराः विटानाम् च नटानाम् च गायकानां तथैव च मूर्खाणामपि दत्त्वा सदा वेष्यापरोऽभवत् स पुनः सर्वरोगार्तो गृहीतो ब्रह्मरक्षसा एवं चिरगते काले पिता तस्य महाधनः पुत्रश्नेहेन सन्तप्तः सत्वरम् द्विजपुङ्गवम् सर्वशास्त्रार्थतत्त्वज्ञम् समागत्य मुनीश्वराः प्रणम्यदण्डवद्विप्रम् दत्त्वा तस्मै महाधनम् पुनर्विज्ञापयामास पुत्रवृत्तमशेषतः श्रुत्वा वृत्तम् द्विजस्तस्य ब्राह्मणैः पण्डितोत्तमैः विचार्य सुचिरम् कालम् विनिश्चित्या ब्राह्मणौ वाच श्रीमद्वृद्धाचलम् नाम स्थानम् सर्वनिषेवितम् सर्वोपद्रवनाशाय शङ्करेण विनिर्मितम् ब्रह्मविष्णवादिभिर्नित्यम् सेवितम् सर्वदादरात् नराणाम् दर्शनादेव वत्सराद् भुक्तिमुक्तिदम् अल्पदानेन सर्वेषाम् महादानफलप्रदम् ब्रह्महत्यासुरापानस्वर्णस्तेयादिनाशनम् अगस्त्येन च रक्षार्थम् लोकानाम् पूजितम् पुरा नदीतीरे सर्वतीर्थ समावृते अस्ति तत्सह पुत्रेण समागत्य मम प्रियः नद्यामस्याम् स्वपुत्रेण सह स्नात्वा दिने दिने श्रीमद्वृद्धाचलेशानम् दण्डवत् प्रणिपत्य च कृत्वा प्रदक्षिणम् भक्त्या शतमष्टोत्तरम् हरम् प्रसादयित्वा सद्वैश्य ब्राह्मणम् चान्यमेव च शिवभक्तम् समाराध्य स्थानेऽस्मिन् श्रद्धया सह पूजया शिवभक्तस्य पुत्रमुद्धरयत्नतः सूतौ उवाच एवमुक्तस्तु वैश्योऽपि ब्राह्मणेन समाहितः सः पुत्रेण चार्थेन भार्यया बन्धुबान्धवैः श्रीमद्बृद्धाचलम् पुण्यम् समागत्य मुनीश्वराः महापाप विनाशने। स्नानं कृत्वा महादेवम् श्रीमद्वृद्धाचलेश्वरम् भक्त्या प्रदक्षिणीकृत्य नित्यमष्टोत्तरं शतम् मनोरमं मठं कृत्वा दत्त्वा तच्छिवयोगिने नित्यम् प्रपूजयामास शिवभक्तानतिप्रियः धनेन धान्येन तिलेन तण्डुलैस्तथैव तैलेन तथोदकेन च दुकूलपुष्पाभरणैरपि द्विजा मनोऽनुकूलेन च पूजनेन एवं संवत्सरेतीते पुत्रो नीरोगताम् गतः पूजया शिवभक्तानाम् निवृत्तो ब्रह्मराक्षसः स पुनः शिवभक्तेभ्यः प्रदत्त्वा धनमर्जितम् अस्मिन् देशे विमुक्तोऽभूत् पूजया परयानया पिता तस्य महाधीमान् देशस्यास्य तपोधनाः ज्ञात्वा माहात्म्यमाह्लादात् सर्वस्वं वेदवित्तमाः प्रदत्त्वा शिवभक्तानां विमुक्तः कर्मबन्धनात् तस्य बन्धुजनाश्चैव शिवभक्तस्य पूजया अनायासेन संसाराद्विमुक्तास्तत्र सुब्रताः अस्मिन् देशे प्रदत्तम् यन्मुष्टिमात्रमपि द्विजाः तदनन्तम् भवत्येव नात्रकार्या विचारणा मुष्टिमात्रं देशे यो देशेऽस्मिन् मुनिसत्तमाः यो भुङ्क्ते तस्य संसारान्न हि मुक्तिः कदाचन अगस्त्यशिष्यो धर्मिष्ठः श्वेताख्यो भगवान् मुनिः वैश्यपुत्रस्य वैश्यस्य बन्धूनामपि सुब्रताः श्रुत्वा मुक्तिमगस्त्येन प्रेरितो मुनिसत्तमाः प्राप्यैतच्छ्रद्धया स्थानम् श्रीमद्वृद्धाचलाभिधम् मणिमुक्तानदीतो ये स्नानम् कृत्वा समाहितः अर्कवारे तथाष्टम्याम् पर्वण्यार्द्रादिने तथा मघर्क्षे च महादेवम् श्रीमद्वृद्धाचलेश्वरम् पूजयामास धर्मात्मा मणिमुक्ता नदीजलैः तज्जलं पूजितं तेन श्वेतेनैवाभवन्नदी नाम्ना श्वेतनदीत्युक्ता सर्वपापविनाशिनी पुनः श्वेतो मुनिः श्रीमान् श्रद्धया परया सह पूजयामास धर्मज्ञः शिवभक्ताननेकधा देवदेवो महादेवः श्रीमद् वृद्धाचलेश्वरः सान्निध्यमकरोत्तस्य तस्य भक्तानाम् पूजया तथा मुनिश्च देवदेवेशं श्रीमद्वृद्धाचलेश्वरम् पूजयामास पुष्पेण पत्रेणैवोदकेन च एतस्मिन्नन्तरे विप्राह शिवस्य परमात्मनः प्रसादाच्छिवभक्तानाम् पूजया परया तथा परमाम् मुक्तिम् मुनिः श्वेतो महामतिः बहुनात्र किमुक्तेन ब्राह्मणा वेदवित्तमाः पूजया शिवभक्तानाम् भोगमोक्षौ न चान्यतः इति श्रुत्वा महात्मानो नैमिषारण्यवासिनः सादरम् पूजयामासुः शिवभक्ताननेकधा पूजया शिवभक्तानाम् प्रसन्नः परमेश्वरः न नर्तपुरतस्तेषाम् मुनीनामम्बिकापतिः मुनयो देवदेवस्य शङ्करस्य शिवस्य तु दृष्ट्वानन्दमहानृत्तमवशा अभवन्मुदा श्रीस्कंदपुराणे श्रीसूत संहिताया शिवमत्म्यखंडे षष्ठो अध्यायः